ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अभिनवा पाठावल्यां नवविंशः पाठः। नवविंशः अकारान्तः पुल्लिङ्गः, नवविंशः शब्दः प्रथमा विभक्तिः एकवचनं, पाठः अकारान्तः पुल्लिङ्गः, पाठशब्दः प्रथमा विभक्तिः एकवचनं, नवविंशः विशेषणं, पाठः विशेष्यः। नव च विंशतिश्च नवविंशतिः, नवविंशतेः पूरणः नवविंशः। 29वां पाठ हरिणः। हरिणः अकारान्तः पुल्लिङ्गः, हरिणशब्दः प्रथमा विभक्तिः एकवचनं, हिरण। एषः हरिणः, एषः सर्वनामपुल्लिङ्ग, एतत् शब्दः प्रथमा विभक्तिः एकवचनं, हरिणः अकारान्तः पुल्लिङ्गः, हरिणशब्दः प्रथमा विभक्तिः एकवचनं, एषः विशेषणं, हरिणः विशेष्यः। यः हिरण। अस्यैव मृग इति नामान्तरम्। अस्य सर्वनामपुल्लिङ्ग, इदं शब्दः षष्ठी विभक्तिः एकवचनं, एव अव्ययः मृगः अकारान्तः पुल्लिङ्गः, मृगशब्दः प्रथमा विभक्तिः एकवचनम्, इति अव्ययः नामान्तरम् अकारान्तः नपुंसकलिङ्ग, नामान्तरशब्दः प्रथमा विभक्तिः एकवचनम्। इसी का मृग ऐसा दूसरा नाम है। अस्य वर्णश्चित्रितो विद्यते। अस्य सर्वनाम पुल्लिङ्ग, इदं शब्दः षष्ठी विभक्तिः एकवचनं, वर्णः अकारान्तः पुल्लिङ्गः, वर्णशब्दः प्रथमा विभक्तिः एकवचनं, चित्रितः अकारान्तः पुल्लिङ्गः, चित्रितशब्दः प्रथमा विभक्तिः एकवचनं, विद्यते विदसत्तायां धातुः लट्लकार प्रथमपुरुषः एकवचनं, चित्रितः विशेषणं, वर्णः विशेष्यः। इसका वर्ण रंग बिरंगा है। केषाञ्चिन् मृगाणां वर्णः धूसरः, कृष्णः, पिङ्गलश्च। केषाञ्चित् अव्ययः मृगाणाम् अकारान्तः पुल्लिङ्गः, मृगशब्दः षष्ठी विभक्तिः बहुवचनं, वर्णः अकारान्तः पुल्लिङ्गः, वर्णशब्दः प्रथमा विभक्तिः एकवचनं, धूसरः अकारान्तः पुल्लिङ्गः, धूसरशब्दः प्रथमा विभक्तिः एकवचनं, कृष्णः अकारान्तः पुल्लिङ्गः, कृष्णशब्दः प्रथमा विभक्तिः एकवचनं, पिङ्गलः अकारान्तः पुल्लिङ्गः, पिङ्गलशब्दः प्रथमा विभक्तिः एकवचनं, च अव्ययः। कुछ हिरणों का वर्ण भूरा, काला और पीला है। प्रकृत्या अयं वन्यः पशुः। प्रकृत्या इकारान्तः स्त्रीलिङ्गः, प्रकृतिशब्दः तृतीया विभक्तिः एकवचनम्, अयं सर्वनामपुल्लिङ्ग, इदं शब्दः प्रथमा विभक्तिः एकवचनं, वन्यः अकारान्तः पुल्लिङ्गः, वन्यशब्दः प्रथमा विभक्तिः एकवचनं, पशुः उकारान्तः पुल्लिङ्गः, पशुशब्दः प्रथमा विभक्तिः एकवचनम्। अयं वन्यः विशेषणे, पशुः विशेष्यः। स्वभाव से यह वन्य पशु है, परम अतीव सौम्यो भीरुश्च न तो हिंस्रः। परम अव्ययः, अतीव अव्ययः, सौम्यः अकारान्तः पुल्लिङ्गः, सौम्यशब्दः प्रथमा विभक्तिः एकवचनं, भीरुः उकारान्तः पुल्लिङ्गः, भीरुशब्दः प्रथमा विभक्तिः एकवचनं, च अव्ययः, न अव्ययः, तु अव्ययः, हिंस्रः अकारान्तः पुल्लिङ्गः, हिंस्रशब्दः प्रथमा विभक्तिः एकवचनं। पर बहुत ही सौम्य और डरपोक है, न कि हिंसक। हिनस्तीति हिंस्रः। तृणानि पर्णानि च हरिणो भक्षयति। तृणानि अकारान्तः नपुंसकलिङ्ग, तृणशब्दः द्वितीया विभक्तिः बहुवचनं, पर्णानि अकारान्तः नपुंसकलिङ्ग, पर्णशब्दः द्वितीया विभक्तिः बहुवचनं, च अव्ययः हरिणः अकारान्तः पुल्लिङ्गः, हरिणशब्दः प्रथमा विभक्तिः एकवचनं, भक्षयति भक्ष अदने धातुः लट्लकार प्रथमपुरुषः एकवचनं। हिरण घास और पत्तों को खाता है। अस्य चत्वारः पादाः कृशाः। अस्य सर्वनामपुल्लिङ्ग, इदं शब्दः षष्ठी विभक्तिः एकवचनं, चत्वारः संख्यावाची चतुर्शब्दः प्रथमा विभक्तिः बहुवचनं, पादाः अकारान्तः पुल्लिङ्गः, पादशब्दः प्रथमा विभक्तिः बहुवचनं, कृशाः अकारान्तः पुल्लिङ्गः, कृशशब्दः प्रथमा विभक्तिः बहुवचनं। चत्वारः कृशाः
विशेषणे पादाः विशेष्यः। इसके 4 पैर पतले हैं। अतएव अयम द्रुतं धावति। अतः अव्ययः एव अव्ययः अयं सर्वनाम पुल्लिंग इदं शब्दः प्रथमा विभक्तिः एकवचनं द्रुतम्। अकारान्तः नपुंसकलिंग द्रुत शब्दः प्रथमा विभक्तिः एकवचनं धावति। धावुगतिशुद्ध्योः धातुः लट् लकार प्रथम पुरुषः एकवचनम्। इसीलिए ही यह शीघ्र भागता है। अस्य उत्प्लवनम जनान आनंदयति। अस्य सर्वनाम पुल्लिंग इदं शब्दः षष्ठी विभक्तिः एकवचनम् उत्प्लवनम्। अकारान्तः नपुंसकलिंग उत्प्लवन शब्दः प्रथमा विभक्तिः एकवचनं जनान्। अकारान्तः पुल्लिंगः जन शब्दः द्वितीया विभक्तिः बहुवचनम् आनंदयति। आंग पूर्वक टुनदि समृद्धो धातुः लट् लकार प्रथम पुरुषः एकवचनम्। इसका कूदना लोगों को आनंदित करता है। यदा अयं महता वेगेन उत्प्लवते तदा आकाशे एव धावति इति न तो भूम्याम् इति दृश्यते। यदा अव्ययः अयं सर्वनाम पुल्लिंग इदं शब्दः प्रथमा विभक्तिः एकवचनं महता तकारान्तः पुल्लिंगः महत् शब्दः तृतीया विभक्तिः एकवचनं वेगेन अकारान्तः पुल्लिंगः वेग शब्दः तृतीया विभक्तिः एकवचनम् उत्प्लवते उत्पूर्वक प्लुङ्गतौ धातुः लट् लकार प्रथम पुरुषः एकवचनं तदा अव्ययः आकाशे अकारान्तः पुल्लिंगः आकाश शब्दः सप्तमे विभक्तिः एकवचनम् एव अव्ययः धावति। धावुगतिशुद्ध्योः धातुः लट् लकार प्रथम पुरुषः एकवचनं न अव्ययः तु अव्ययः भूम्याम्। इकारान्तः स्त्रीलिंगः भूमि शब्दः सप्तमे विभक्तिः एकवचनम् इति अव्ययः दृश्यते। दृशिर् प्रेक्षणे धातुः लट् लकार प्रथम पुरुषः एकवचनम्। महता विशेषणं वेगेन विशेष्यः। जब यह बहुत वेग से दौड़ता है तब आकाश में ही दौड़ रहा है न कि भूमि पर, ऐसा दिखता है। हरिणस्य द्वे शृंगे स्तः। हरिणस्य अकारान्तः पुल्लिंगः हरिण शब्दः षष्ठी विभक्तिः एकवचनं द्वे। सर्वनाम नपुंसकलिंग द्विशब्दः प्रथमा विभक्तिः द्विवचनं शृंगे। अकारान्तः नपुंसकलिंग शृंग शब्दः प्रथमा विभक्तिः द्विवचनं स्तः। असभुवि धातुः लट् लकार प्रथम पुरुषः द्विवचनं द्वे विशेषणं शृंगे विशेष्यः। हिरण के 2 सींग हैं। कठिने तीक्ष्णाग्रे च एते शृंगे। कठिने अकारान्तः नपुंसकलिंग कठिन शब्दः प्रथमा विभक्तिः द्विवचनं तीक्ष्णाग्रे। अकारान्तः नपुंसकलिंग तीक्ष्णाग्र शब्दः प्रथमा विभक्तिः द्विवचनं च अव्ययः एते। सर्वनाम नपुंसकलिंग एतत् शब्दः प्रथमा विभक्तिः द्विवचनं शृंगे। अकारान्तः नपुंसकलिंग शृंग शब्दः प्रथमा विभक्तिः द्विवचनं। कठिने तीक्ष्णाग्रे एते विशेषणानि शृंगे विशेष्यः। तीक्ष्णम् अग्रम यस्य तत् तीक्ष्णाग्रम ते तीक्ष्णाग्रे। ये सींग कठोर और नुकीले हैं। प्रतिशृंगम कतिपयाः लघ्व्यः शाखाः सन्ति। प्रतिशृंगम अव्ययः कतिपयाः आकारान्तः स्त्रीलिंगः कतिपया शब्दः प्रथमा विभक्तिः बहुवचनं लघ्व्यः। ईकारान्तः स्त्रीलिंगः लघ्वी शब्दः प्रथमा विभक्तिः बहुवचनं शाखाः। आकारान्तः स्त्रीलिंगः शाखा शब्दः प्रथमा विभक्तिः बहुवचनं सन्ति। असभुवि धातुः लट् लकार प्रथम पुरुषः बहुवचनं। कतिपयाः लघ्व्यः विशेषणे शाखाः विशेष्यः। श्रृंगम श्रृंगम प्रति प्रतिशृंगम। प्रत्येक सींग के कुछ छोटी शाखाएं हैं। कोमलम खलु मृगस्य रूपम नयने निर्मले तरले च।
कोमलम् अकारान्तः नपुंसकलिङ्ग कोमलशब्दः प्रथमा विभक्तिः एकवचनं। खलु अव्ययः मृगस्य अकारान्तः पुल्लिङ्गः मृगशब्दः षष्ठी विभक्तिः एकवचनं। रूपम् अकारान्तः नपुंसकलिङ्ग रूपशब्दः प्रथमा विभक्तिः एकवचनं। नयने अकारान्तः नपुंसकलिङ्ग नयनशब्दः प्रथमा विभक्तिः द्विवचनं। निर्मले अकारान्तः नपुंसकलिङ्ग निर्मलशब्दः प्रथमा विभक्तिः द्विवचनं। तरले अकारान्तः नपुंसकलिङ्ग तरलशब्दः प्रथमा विभक्तिः द्विवचनं। च अव्ययः कोमलं विशेषणं रूपं विशेष्यः। निर्मले तरले विशेषणे नयने विशेष्यः। मृग का रूप कोमल है और आँख निर्मल और तरल है। नैतच्चित्रं यत् एतादृशं मृगं दृष्ट्वा भगवती सीतादेव्यपि मोहिता। न अव्ययः एतत् सर्वनाम नपुंसकलिङ्ग एतत् शब्दः प्रथमा विभक्तिः एकवचनं। चित्रम् अकारान्तः नपुंसकलिङ्ग चित्रशब्दः प्रथमा विभक्तिः एकवचनं। यत् अव्ययः एतादृशम् अकारान्तः पुल्लिङ्गः एतादृशशब्दः द्वितीया विभक्तिः एकवचनं। मृगम् अकारान्तः पुल्लिङ्गः मृगशब्दः द्वितीया विभक्तिः एकवचनं। दृष्ट्वा अव्ययः भगवती ईकारान्तः स्त्रीलिङ्गः भगवती शब्दः प्रथमा विभक्तिः एकवचनं। सीतादेवी ईकारान्तः स्त्रीलिङ्गः सीतादेवी शब्दः प्रथमा विभक्तिः एकवचनम्। अपि अव्ययः मोहिता आकारान्तः स्त्रीलिङ्गः मोहिता शब्दः प्रथमा विभक्तिः एकवचनम्। एतत् विशेषणं चित्रं विशेष्यः। एतादृशं विशेषणं मृगं विशेष्यः। भगवती विशेषणं सीतादेवी विशेष्यः। मोहिता विशेषणम्। सीता च सा देवी च सीता देवी। यह विचित्र नहीं कि इस प्रकार के मृग को देखकर भगवती सीता देवी भी मोहित हुई। अथ कश्चित् धरिणः कस्मिन्नप्यरण्ये अवसत्। अथ अव्ययः कश्चित् अव्ययः हरिणः अकारान्तः पुल्लिङ्गः हरिणशब्दः प्रथमा विभक्तिः एकवचनं। कस्मिन् सर्वनाम नपुंसकलिङ्ग किं शब्दः सप्तमी विभक्तिः एकवचनम्। अपि अव्ययः अरण्ये अकारान्तः नपुंसकलिङ्ग अरण्यशब्दः सप्तमी विभक्तिः एकवचनम्। अवसत् वसनिवासे धातुः लङ् लकार प्रथमपुरुषः एकवचनं। कश्चित् विशेषणं हरिणः विशेष्यः। कस्मिन् विशेषणम् अरण्ये विशेष्यः। कोई हिरन किसी जंगल में रहा। कदाचित् स जलं पातुं तडागम् अगच्छत्। कदाचित् अव्ययः सः सर्वनाम पुल्लिङ्ग तत् शब्दः प्रथमा विभक्तिः एकवचनं। जलम् अकारान्तः नपुंसकलिङ्ग जलशब्दः द्वितीया विभक्तिः एकवचनं। पातुम् अव्ययः तडागम् अकारान्तः पुल्लिङ्गः तडागशब्दः द्वितीया विभक्तिः एकवचनं। अगच्छत् गम्लृ गतौ धातुः लङ् लकार प्रथमपुरुषः एकवचनं। किसी समय वह जल पीने के लिए तालाब को गया। तत्र जले स्वशरीरस्य प्रतिबिम्बं दृष्ट्वा सो अचिन्तयत्। तत्र अव्ययः जले अकारान्तः नपुंसकलिङ्ग जलशब्दः सप्तमी विभक्तिः एकवचनं। स्वशरीरस्य अकारान्तः नपुंसकलिङ्ग स्वशरीरशब्दः षष्ठी विभक्तिः एकवचनं। प्रतिबिम्बम् अकारान्तः पुल्लिङ्गः प्रतिबिम्बशब्दः द्वितीया विभक्तिः एकवचनं। दृष्ट्वा अव्ययः सः सर्वनाम पुल्लिङ्ग तत् शब्दः प्रथमा विभक्तिः एकवचनम्। अचिन्तयत् चिति संजाने धातुः लङ् लकार प्रथमपुरुषः एकवचनं। स्वस्य शरीरं स्वशरीरं तस्य स्वशरीरस्य। वहाँ जल में अपने शरीर के छाया को देखकर उसने सोचा। हन्त कृशा मम पादाः। हन्त अव्ययः कृशा अकारान्तः पुल्लिङ्गः कृशशब्दः प्रथमा विभक्तिः बहुवचनं। मम अव्ययः पादाः अकारान्तः पुल्लिङ्गः पादशब्दः प्रथमा विभक्तिः बहुवचनं।
कृशाः विशेषणं पादाः विशेष्यः। मेरे पाँव पतले हैं। अहो शोभने मम श्रृंगे धिग् एतान् पादान्। अहो अव्ययः शोभने अकारान्तः नपुंसकलिंग शोभन शब्दः प्रथमा विभक्तिः द्विवचनं। मम सर्वनाम अस्मत् शब्दः षष्ठी विभक्तिः एकवचनं। श्रृंगे अकारान्तः नपुंसकलिंग श्रृंग शब्दः प्रथमा विभक्तिः द्विवचनं। धिक् अव्ययः एतान् सर्वनाम पुल्लिंग एतत् शब्दः द्वितीया विभक्तिः बहुवचनं। पादान् अकारान्तः पुल्लिंगः पादशब्दः द्वितीया विभक्तिः बहुवचनं। शोभने विशेषणे विशेषणं श्रृंगे विशेष्यः। एतान् विशेषणं पादान् विशेष्यः। ओहो मेरे सुंदर सींग और इन पैरों को धिक्कार है। दिष्ट्या एताभ्यां श्रृंगाभ्याम अलंकृतोस्मि। दिष्ट्या इकारान्तः स्त्रीलिंगः दिष्टि शब्दः तृतीया विभक्तिः एकवचनं। एताभ्यां सर्वनाम नपुंसकलिंग एतत् शब्दः तृतीया विभक्तिः द्विवचनं। श्रृंगाभ्याम अकारान्तः नपुंसकलिंग श्रृंग शब्दः तृतीया विभक्तिः द्विवचनं। अलंकृतः अकारान्तः पुल्लिंगः अलंकृत शब्दः प्रथमा विभक्तिः एकवचनम्। अस्मि असभुवि धातुः लट्लकार उत्तमपुरुषः एकवचनम्। एताभ्यां विशेषणं श्रृंगाभ्यां विशेष्यः। सौभाग्य से मैं इन सींगों के द्वारा अलंकृत हूँ। अनन्तरं यावत् इतस्ततः अचरत् स तस्य तडागस्य तीरे तावत् तत्र प्राप्तः कोऽपि व्याधः बहवः कुक्कुराश्च। अनन्तरम् अकारान्तः नपुंसकलिंग अनन्तर शब्दः प्रथमा विभक्तिः एकवचनं। यावत् अव्ययः इतस्ततः अव्ययः अचरत् चरगति भक्षणयोः धातुः लङ्लकार प्रथमपुरुषः एकवचनं। सः सर्वनाम पुल्लिंग तत् शब्दः प्रथमा विभक्तिः एकवचनं। तस्य सर्वनाम पुल्लिंग तत् शब्दः षष्ठी विभक्तिः एकवचनं। तडागस्य अकारान्तः पुल्लिंगः तडाग शब्दः षष्ठी विभक्तिः एकवचनं। तीरे अकारान्तः नपुंसकलिंग तीर शब्दः सप्तमे विभक्तिः एकवचनं। तावत् अव्ययः तत्र अव्ययः प्राप्तः अकारान्तः पुल्लिंगः प्राप्त शब्दः प्रथमा विभक्तिः एकवचनं। कः सर्वनाम पुल्लिंग किं शब्दः प्रथमा विभक्तिः एकवचनम्। अपि अव्ययः व्याधः अकारान्तः पुल्लिंगः व्याध शब्दः प्रथमा विभक्तिः एकवचनं। बहवः उकारान्तः पुल्लिंगः बहु शब्दः प्रथमा विभक्तिः बहुवचनं। कुक्कुराः अकारान्तः पुल्लिंगः कुक्कुर शब्दः प्रथमा विभक्तिः बहुवचनं। च अव्ययः बाद में वह जब तक इधर उधर तालाब के किनारे घूमा उतने में वहाँ कोई व्याध और बहुत सारे कुत्ते आए। तान् दृष्ट्वा महता वेगेन उत्प्लुत्य अधावत् सः मृगः। तान् सर्वनाम पुल्लिंग तत्शब्दः द्वितीया विभक्तिः बहुवचनं। दृष्ट्वा अव्ययः महता तकारान्तः पुल्लिंगः महत् शब्दः तृतीया विभक्तिः एकवचनं। वेगेन अकारान्तः पुल्लिंगः वेग शब्दः तृतीया विभक्तिः एकवचनं। उत्प्लुत्य अव्ययः उत्प्लुत्य अव्ययः अधावत् धावुकतिशुद्ध्योः धातुः लङ्लकार प्रथमपुरुषः एकवचनं। सः सर्वनाम पुल्लिंग तत्शब्दः प्रथमा विभक्तिः एकवचनं। मृगः अकारान्तः पुल्लिंगः मृग शब्दः प्रथमा विभक्तिः एकवचनं। महता विशेषणं वेगेन विशेष्यः। सः विशेषणं मृगः विशेष्यः। उनको देखकर वह मृग बहुत वेग से कूदता कूदता हुआ दौड़ा। ते कुक्कुरास्तमन्वधावन्। ते सर्वनाम पुल्लिंग तत्शब्दः प्रथमा विभक्तिः बहुवचनं। कुक्कुराः अकारान्तः पुल्लिंगः कुक्कुर शब्दः प्रथमा विभक्तिः बहुवचनं। तं सर्वनाम पुल्लिंग तत्शब्दः द्वितीया विभक्तिः एकवचनं। अन्वधावन् अनुपूर्वक धावुगतिशुद्ध्योः धातुः लङ्लकार प्रथमपुरुषः बहुवचनं। ते विशेषणं कुक्कुराः विशेष्यः। वे कुत्ते उसके पीछे दौड़े। तं मृगं ग्रहीतुं ते अक्षमाः।
तं सर्वनाम पुल्लिंग तत्शब्दः द्वितीया विभक्तिः एकवचनं। मृगम् अकारान्तः पुल्लिङ्गः मृगशब्दः द्वितीया विभक्तिः एकवचनं। ग्रहीतुम् अव्ययः ते सर्वनाम पुल्लिंग तत्शब्दः प्रथमा विभक्तिः बहुवचनम्। अक्षमाः अकारान्तः पुल्लिङ्गः अक्षमशब्दः प्रथमा विभक्तिः बहुवचनम्। उस मृग को, उस हिरण को पकड़ने के लिए वे समर्थ नहीं। परम अकस्मात् संलग्ने तस्य श्रृंगे केनापि गुल्मेन। परम अव्ययः अकस्मात् अव्ययः संलग्ने अकारान्तः नपुंसकलिंग संलग्न शब्दः प्रथमा विभक्तिः द्विवचनं। तस्य सर्वनाम पुल्लिंग तत्शब्दः षष्ठी विभक्तिः एकवचनं। श्रृंगे अकारान्तः नपुंसकलिंग श्रृंग शब्दः प्रथमा विभक्तिः द्विवचनं। केन सर्वनाम पुल्लिंग किं शब्दः तृतीया विभक्तिः एकवचनम्। अपि अव्ययः गुल्मेन अकारान्तः पुल्लिंगः गुल्म शब्दः तृतीया विभक्तिः एकवचनम्। संलग्ने विशेषणम श्रृंगे विशेष्यः। पर अकस्मात उसके सींग किसी झाड़ी के द्वारा अटक गई। तेन सह तत्र निरुद्धो अभवत्। तेन सर्वनाम नपुंसकलिंग तत्शब्दः तृतीया विभक्तिः एकवचनं। सः सर्वनाम पुल्लिंग तत्शब्दः प्रथमा विभक्तिः एकवचनं। तत्र अव्ययः निरुद्धः अकारान्तः पुल्लिंगः निरुद्ध शब्दः प्रथमा विभक्तिः एकवचनम्। अभवत् भूसत्तायां धातुः लङ् लकार प्रथम पुरुषः एकवचनम्। उससे वह वहाँ रुक गया। तस्मात् गुल्मात् आत्मानं मोचयितुं सः अक्षमः। तस्मात् सर्वनाम पुल्लिंग तत्शब्दः पंचमी विभक्तिः एकवचनं। गुल्मात् अकारान्तः पुल्लिंगः गुल्म शब्दः अकारान्तः पुल्लिंगः गुल्म शब्दः पंचमी विभक्तिः एकवचनम्। आत्मानं नकारान्तः पुल्लिंगः आत्मन् शब्दः द्वितीया विभक्तिः एकवचनं। मोचयितुम् अव्ययः सः सर्वनाम पुल्लिंग तत्शब्दः प्रथमा विभक्तिः एकवचनम्। अक्षमः अकारान्तः पुल्लिंगः अक्षम शब्दः प्रथमा विभक्तिः एकवचनम्। उस पेड़ से अपने को छुड़ाने को वह समर्थ नहीं। उस पेड़ से अपने आप को उस पेड़ से छुड़ाने को वह समर्थ नहीं। महता वेगेन आत्मानं मोचयितुं सः अयतत। महता तकारान्तः पुल्लिंगः महत् शब्दः तृतीया विभक्तिः एकवचनं। वेगेन अकारान्तः पुल्लिंगः वेग शब्दः तृतीया विभक्तिः एकवचनम्। आत्मानं नकारान्तः पुल्लिंगः आत्मन् शब्दः द्वितीया विभक्तिः एकवचनं। मोचयितुम् अव्ययः सः सर्वनाम पुल्लिंग तत्शब्दः प्रथमा विभक्तिः एकवचनम्। अयतत यति प्रयत्ने धातुः लङ् लकार प्रथम पुरुषः एकवचनम्। वह अपने आप को छुड़ाने के लिए बहुत वेग से प्रयत्न किया, किंतु विफला जातास्तस्य प्रयत्नाः। किंतु अव्ययः विफलाः अकारान्तः पुल्लिंगः विफल शब्दः प्रथमा विभक्तिः बहुवचनं। जाताः अकारान्तः पुल्लिंगः जात शब्दः प्रथमा विभक्तिः बहुवचनं। तस्य सर्वनाम पुल्लिंग तत्शब्दः षष्ठी विभक्तिः एकवचनं। प्रयत्नाः अकारान्तः पुल्लिंगः प्रयत्न शब्दः प्रथमा विभक्तिः बहुवचनं। पर उसके प्रयत्न विफल हुए। अत्रांतरे तत्र प्राप्तास्ते कुक्कुराः तं व्यापादयन्। अत्र अव्ययः अंतरे अव्ययः तत्र अव्ययः प्राप्ताः अकारान्तः पुल्लिंगः प्राप्त शब्दः प्रथमा विभक्तिः बहुवचनं। ते सर्वनाम पुल्लिंग तत्शब्दः प्रथमा विभक्तिः बहुवचनं। कुक्कुराः अकारान्तः पुल्लिंगः कुक्कुर शब्दः प्रथमा विभक्तिः बहुवचनं। तं सर्वनाम पुल्लिंग तत्शब्दः द्वितीया विभक्तिः एकवचनं। व्यापादयन् वि आङ् पूर्वक पदगतौ धातुः लङ् लकार प्रथम पुरुषः बहुवचनं। प्राप्ताः ते विशेषणे कुक्कुराः विशेष्यः। इसी बीच वहाँ आए हुए
वे कुत्ते उसको मार डाले। मरणकाले सः मृगो अचिन्तयत्। मरणकाले अकारान्तः पुल्लिङ्गः मरणकालशब्दः सप्तमे विभक्तिः एकवचनं सः सर्वनामपुल्लिङ्गः तत् शब्दः प्रथमा विभक्तिः एकवचनं मृगः अकारान्तः पुल्लिङ्गः मृगशब्दः प्रथमा विभक्तिः एकवचनम् अचिन्तयत् चिति संज्ञाने धातुः लङ्लकार प्रथमपुरुषः एकवचनं सः विशेषणं मृगः विशेष्यः। मरणस्य कालः मरणकालः तस्मिन् मरणकाले वह मृग मरते समय सोचा। उस मृग ने मरते समय सोचा। हा कष्टम हा अव्ययः कष्टम अकारान्तः नपुंसकलिङ्गः कष्टशब्दः प्रथमा विभक्तिः एकवचनं हा कष्ट। पादैः रक्षितो अहम्। पादैः अकारान्तः पुल्लिङ्गः पादशब्दः तृतीया विभक्तिः बहुवचनं रक्षितः अकारान्तः पुल्लिङ्गः रक्षितशब्दः प्रथमा विभक्तिः एकवचनम् अहं सर्वनाम अस्मत् शब्दः प्रथमा विभक्तिः एकवचनं मैं पैरों के द्वारा रक्षित किया गया हूँ। परम शृंगाभ्यां हतोस्मि इति परम परम अव्ययः शृंगाभ्याम् अकारान्तः नपुंसकलिङ्गः शृङ्गशब्दः तृतीया विभक्तिः द्विवचनं हतः अकारान्तः पुल्लिङ्गः हतशब्दः प्रथमा विभक्तिः एकवचनम् अस्मि असभुवि धातुः लट्लकार उत्तमपुरुषः एकवचनम् इति अव्ययः पर सींगों के द्वारा मारा गया हूँ ऐसा।